Actor play Kannamma. Shuklam Bharadram Vishnu Shashivarnam Chaturбhujam Prasannavanam Jaya Sarvavignopashantaya Ayam Muhurtastu Tadeva Lagnam Sudinam Tadeva Tarabalam Chandrabalam Tadeva Vidyabalam Daivabalam Tadeva Lakshmi Pate Tem Gri Yugam Smarami Ayam Muhurtam Samuhurtastu Labastesham Jayastesham Kutastesham Parabhava येषामिन्दीवरश्यामो हृदयस्थो जनार्दनः आपदमहामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सुमुखैश्च दन्तश्च कपिलो गजकर्णिकलम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः बालचन्द्रो गजाननः वक्रतुंड शूर्पकर्णो हेरंबु स्कंदपूर्वजः अष्टावष्टच नामानि पठेच्चन यादपि विद्यारंभे विवाहे च प्रवेशे निर्गमे तदा संग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते अभीप्सितार्थं सिद्ध्यर्थं पूजितो यस्युरैरपि सर्वविघ्नच्ಛಿದೇತಸ್ಮೈ ಗಣಾಧಿಪತಯೇ ನಮಃ. దండం పెట్టుకోమా. ఓం మమోపాత దురిత క్షయద్వార శ్రీ పరమేశ్వర ప్రీత్యర్థం शुभे शोभने मुहूर्ते आद्य ब्राह्मण द्वितीया परार्थे श्वेतवराहकल्पे वैवत्सव मन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरो दक्षिणदिग्भागे श्रीशैले ईशान्यप्रदेशे